देशवासियों नमो नमः। भारतस्य संविधानम् उद्देशिका वयम् भारतस्य जना भारतम् संपूर्ण प्रभुत्व संपन्नम् समाजवादिनम् संप्रदाय निरपेक्षम् लोकतंत्रात्मकम् गणराज्यम् विधातुं तस्य समस्तान् नागरिकांश्च सामाजिकम् आर्थिकम् राजनीतिकम् च न्यायम् विचारस्य अभिव्यक्ते आस्थाया धर्मस्य उपासनायाश्च स्वतंत्रता प्रतिष्ठाया अवसरस्य च समतां प्राप्ति तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च समीक्षायां बन्धुतां वर्धयितुं कृतसङ्कल्पा अस्याम् अस्मद्विधायां संविधानसभायाम् अद्य क्रिस्तीये नवचत्वारिंशदधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षडधिकद्विसहस्रतमे विक्रम संवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेन इदं संविधानम् अङ्गीकृतम् अधिनियमितम् आत्मार्थिकं च कुर्मः। धन्यवादः।